यानव्योऽस्मान् स्वस्ति भिरति दुर्गाणि विश्वा पृथिवी बहुलान उर्वे भवातोकायतनया शम्यो विश्वान्यो दुर्गः जातवेदस्यन् दुर्ननावादिर्गादिवर्षी मनसा गृणानो अस्माकं बोध्यविता तस्मभ्यं दशोभगमाय जस्वान्द्रविष्णोर्हंसदेवाविषन्नसानो वैष्णवेन् लोक इहमादयन्ताय विद्महे कन्याकुमारि धीमहि सहस्रपरमा देवी शवमूलकुला हरतु मे पापं दूर्वादस्वप्रणाशेकस्नानं समर्पयामि गोदावरी गौतमी माता उच्यते गोदावरी गौतमी मातृकायै नमः धूपमाघ्रापयामि रामोऽस्य मुखमासै बाहोराजन्यकृतः द्वैष्यः शूद्रो जायत गोदावरी गौतमी मातृकायै नमः सन्दर्शयामि सिद्धाचार्यं समर्पयामि वामनसो जातः सूर्यो जायत इन्द्रश्च अग्निश्च महाद्वायुरजायत गोदावरी गौतमी मातृकायै नमः नैवेद्यं निवेदयामि गायत्र्या प्रोक्षार्वा सत्येन परिशिञ्चामि इति सायं परिशिञ्चति अमृतमस्तु प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा नैवेद्यं निवेदयामि ॐ नाभ्यासीदन्तरिक्षं गोदावरी गौतमी मातृकायै नमः ताम्बूलं समर्पयामि ॐ हिरण्यगर्भस्समवर्तदाग्रे भूतस्य जातप्रतिरेकासीत् सदाधारपदवीं जामते मां तस्मै देवाय अभिषामि देवां समर्पयामि ॐ देवाहमेदं पुरुषं महान्तं नं तव षष्ठपादे सर्वाणि रूपाणि विचित्य धीरः कृत्वा भिवदन्यदास्ते गंगा गोदावरी गौतमी मातृकायै नमः नानाविध नीराजनानि संदर्शयामि ఓకే ఇంకే వాళ్ళకి అంత నిండుగా వచ్చేటట్లే రండమ్మా అందకండి